नमस्कारः। वयं कोविड संदर्भे समासं पठामः स्म। अद्य वयं तृतीयं पाठं द्रक्ष्यामः। प्रथमः खण्डः स्वाभाविकमेव अस्ति, तत्र समाससन्दर्भे वर्तते। वयमत्र पश्यामः, पुस्तकं हस्ते स्वीकुर्मः। अत्र तृतीयं पाठं पश्यामः। तृतीयः पाठः समासः, अतः कर्मधारयः। अद्य वयं कर्मधारयः इति समासस्य सन्दर्भे किञ्चित् पठिष्यामः। तस्मात् पूर्वं पुनः एकवारं स्मारयामि, संस्कृतभारत्याः एकं पुस्तकं समासः इति वर्तते। अहं पुनः पुनः पूर्वमपि उक्तवान्, इदं पुस्तकम् अस्माकम् आधाररूपेण भवेत्। अत्रापि भवन्तः द्रक्ष्यन्ते, अत्र कर्मधारयविषये सूचना प्रदत्ता अस्ति। अधः अनेके नियमाः अपि दत्ताः सन्ति। यदि वयं तत्र द्रक्ष्यामः, वयं सम्यक् रूपेण समासम् अवगमिष्यामः। एतस्मात् पूर्वं वयं किं किं पठितवन्तः? तृतीयः पाठः अस्ति। स्वाभाविकं वर्तते यत् पूर्वं प्रथमः पाठः, द्वितीयः पाठः। प्रथमे पाठे वयं समास संदर्भे सामान्यं परिचयं प्राप्तवन्तः। तत्र वयं दृष्टवन्तः समासः इत्यनेन कः अभिप्रायः, कथं क्रियते, वयं तत्र जानीमः। प्रक्रिया संदर्भे पदं भवति, पदं पूर्वं प्रातिपदिकरूपेण आगच्छति, मूलरूपेण भवति, तत्पश्चात् मेलनं क्रियते। अर्थात् शब्दानां समासः भवति, पदानां समासः न भवति। पदं शब्दस्य स्वरूपं स्वीकरोति, तत्पश्चात् मेलनं भवति इति वयं प्रथमे पाठे किञ्चित् संक्षेपेण ज्ञातवन्तः। द्वितीये पाठे वयं समासस्य भेदान् पठितवन्तः। कति भेदाः सन्ति? तेषु भेदेषु एव एकः समासः अस्ति, कर्मधारयः। अतएव अद्य वयं कर्मधारयः इति समासं पठिष्यामः। एकवारं वयं कानिचित् उदाहरणानि पश्यामः। कानिचित् वाक्यानि सन्ति। एतेषु वाक्येषु समस्तपदानां प्रयोगः कृतः अस्ति। भवन्तः जानन्ति, परिचयसन्दर्भे वयं ज्ञातवन्तः, समस्तपदम् अर्थात् यदा मेलनं भवति, विग्रहरूपं यत्र वयं पृथक् पृथक् इति कुर्मः। तया दृष्ट्या वयम् अस्मिन् पुस्तके पश्यामः, पृष्ठसङ्ख्या 54 इति पश्यन्तु। अत्र कानिचित् वाक्यानि सन्ति। अहमत्र 6 वाक्यानि स्वीकृतवान्, तत्पश्चात् अग्रे अपि वाक्यानि स्वीकरिष्यामि। यदा अहं पठिष्यामि, भवतां हस्ते यदि पुस्तकं भवति, तत्रापि भवन्तः पश्यन्ति, सम्यक् भविष्यति। अतः कृपया पुस्तकानि स्वहस्ते स्थापयन्तु। अत्र भवन्तः द्रक्ष्यन्ति, यानि वाक्यानि सन्ति, वाक्येषु कानिचित् पदानि रेखाङ्कितरूपेण सन्ति। अहमत्र वर्गाकारे स्थापितवान्। यथा प्रथमे वाक्ये श्वेताम्बरं, द्वितीये वाक्ये नीलमेघः, तृतीये वाक्ये घनश्यामः, चतुर्थे वाक्ये हिमशीतलं, पंचमे वाक्ये राजऋषिः, षष्ठे वाक्ये करकिसलयेन। भवतां पुस्तके एतानि पदानि स्थूलरूपेण सन्ति। अत्र तु अहं रेखाङ्कनं कृतवान्, परन्तु अत्र स्थूलरूपेण तानि पदानि सन्ति। अधुना वयं पठामः। जैनमुनिः श्वेताम्बरं धरति, आकाशे नीलमेघः दृश्यन्ते, कृष्णः घनश्यामः आसीत्, हिमशीतलं पेयम् आरोग्याय न भवति, जनकः
राजऋषिः आसीत् प्रमद्वरा करकिसलयेन पुष्पाणि अवचिनोति। अधुना वयं रेखांकितानि पदानि पश्यामः। श्वेतांबरं बहु स्पष्टरूपेण दृश्यते। अत्र शब्दद्वयमस्ति श्वेत पुनः अंबरम्। अत्र वयं द्रक्ष्यामः सन्धि अस्ति। वयं परिचयसन्दर्भे पठितवन्तः यदा यदा समासः भवति तदा शब्दानां यदा योजनं भवति यदि अपेक्षितः तदा आवश्यकरूपेण एव सन्धिः करणीयः भवति। यथा अत्रापि आसीत् श्वेत अंबरम्, अतएव सन्धि अभवत्। वयं द्रक्ष्यामः पूर्व शब्दस्य अन्तिमः वर्णः कः अस्ति, पर शब्दस्य प्रथमः वर्णः कः अस्ति। यदा वयं विग्रहं करिष्यामः तदा द्रक्ष्यामः। एवमेव अत्रापि स्पष्टमस्ति नीलः एक शब्दः, मेघः द्वितीय शब्दः। अत्रापि घन एक शब्दः, श्यामः द्वितीयः शब्दः। अत्रापि हिम एक शब्दः, शीतलं द्वितीयः शब्दः। अत्रापि राज एक शब्दः, राजन् इति मूलमस्ति, तस्य राज इति अवशिष्टम् अस्ति। पुनः ऋषिः सन्धिः अभवत्, वयं द्रक्ष्यामः। एवमेव करकिसलयेन वयम् अत्र दृष्टवन्तः एकं समस्तपदे कानि तानि समस्तपदानि श्वेतांबरं, नीलमेघः, घनश्यामः, हिमशीतलं, राजऋषिः, करकिसलयेन एतानि समस्तपदानि सन्ति। एतेषु शब्दद्वयं वर्तते। अधुना किञ्चित् विग्रहरूपेण पश्यामः। अत्र अस्ति श्वेतांबरम्। अत्र वयं पश्यामः श्वेतम् अंबरं मूलतः, परन्तु एका अन्या शैली अपि अस्ति। श्वेतं च तत् अंबरम्। अन्या अपि शैली अस्ति श्वेतं च तत् अंबरं च इति। परन्तु सामान्यतः यत्र समासः अभवत् तत्र श्वेतम् अंबरम्, अतएव अहं च तत् इति शब्दद्वयम् अथवा पदद्वयं कोष्ठके स्थापितवान्। नीलमेघः, नीलः मेघः विग्रहरूपं तत्र वर्तते। घनश्यामः, घन एव श्यामः। अत्र वयं पश्यामः इव मध्ये अस्ति, परन्तु अत्र अस्य प्रयोगः न अस्ति। किमर्थं पश्चात् द्रक्ष्यामः। हिमशीतलं, हिमम् एव शीतलं। राजऋषिः, राजा ऋषिः एव। करकिसलयेन, करः किसलयः इव। अतएव पश्यामः अत्र समासः कयोः पदयोः मध्ये अभवत्। श्वेतम् अंबरं, नीलः मेघः, घन श्यामः, हिमं शीतलं, राजा ऋषिः, करः किसलयः। यदि वयं स्वपुस्तकं पश्यामः एकवारम् अर्थमपि अवगमिष्यामः, तत्पश्चात् किञ्चित् अस्माकं स्पष्टता अधिकरूपेण भविष्यति इति पश्यामः। जैनमुनिः श्वेतांबरं धरति। जैनमुनि श्वेत वस्त्र धारण करता है। आकाशे नीलमेघः दृश्यन्ते। आकाश में नील वर्ण के मेघ, मैंने वर्ण अपनी ओर से जोड़ा है। नील मेघ, नीले मेघ हिंदी की दृष्टि से दृश्यन्ते, दिखते हैं। कृष्णः घनश्यामः आसीत्। कृष्ण घन के समान श्याम थे। हिमशीतलं पेयम आरोग्याय न भवति। हिमम एव शीतलम, हिम के समान शीतल पेय जो है,
जिसे हम पीते हैं वह आरोग्याय, संस्कृत में स्वास्थ्य के लिए एक अन्य पद है आरोग्य। आ संपूर्णता की दृष्टि के भाव को प्रकट करता है, तो यहाँ आरोग्य का अर्थ केवल रोग का होना नहीं है। आरोग्य जब आता है मानसिक दृष्टि से भी, शारीरिक दृष्टि से भी, भावात्मक दृष्टि से भी यह भाव आता है, इसलिए आरोग्य है। और सामान्य अर्थ है स्वास्थ्य, स्वास्थ्य के लिए नहीं होता। जनकः राज ऋषि आसीत, जनक राज ऋषि के समान थे। राजा जनक ऋषि ही थे, यह मानकर चलिए। प्रमद्वरा कर किसलयेन पुष्पाणि अवचिनोति, प्रमद्वरा कर हाथ, किसलय कोमल, जो एक पौधे का बहुत कोमल भाग होता है वो किसलय कहलाता है। तो कोमल हाथों से, किसलय के समान कोमल हाथों से फूलों का चयन करती है। यहाँ हमने भाव देखा तो एक बात तो बहुत स्पष्ट हो पा रही है। जब मैं कहता हूँ जैन मुनि श्वेतम अंबरम धरती, तो श्वेतम अंबरम, थोड़ा सा ध्यान दीजिए। आपने जो पूर्व के पाठों में पढ़ा था, किंचित अवधानम यच्छन्तु, पूर्व पाठेषु भवन्तः पठितवन्तः, किंचित वयम प्रथमे प्रवेशे भागे पठितवन्तः, किंचित परिचये पठितवन्तः, किंचित वयम शिक्षायाम पठितवन्तः, विशेषण और विशेष्य के बारे में। तो स्पष्ट रूप से ध्यान आएगा, श्वेतम विशेषण है और यह अंबरम विशेष्य है। इसी तरह से घन इव श्यामः हिमम इव शीतलम, तो यहाँ विशेषण विशेष्य या गुण गुणी के रूप में हमारे समक्ष पद आ रहे हैं। और कई बार हम देखेंगे, थोड़ा समझेंगे, हम कहीं बल देना चाहते हैं। इस प्रकार से जब सामान्यतः विशेषण विशेष्य के बीच में समास होता है, अनेन प्रकारेण यदा विशेषण विशेष्य मध्ये समासः भवति सह समासः कथ्यते कर्मधारयः। क्या कहलाता है वह समास? किम कथ्यते सह समासः? कर्मधारयः। तो कर्मधारयः इति समासः विशेषण विशेष्य मध्ये भवति। एषः एव अस्माकं प्रमुखः शिक्षण बिंदुः वर्तते। अहं पुनः वदामि, कर्मधारयः समासः इति विशेषण विशेष्य मध्ये भवति। सामान्य एक परिभाषा हमारे सामने आती है। अत्र हम किंचित लिखितवान् पश्यन्तु। तुलना, संभावना, अवधारणा, उदाहरणानि वयम् अग्रे द्रक्ष्यामः। तुलना, यदि तुलना क्रियते, वयं जानीमः, वयं पठितवन्तः, उपमा उपमेय रूपेण, अर्थात तुलना यदि क्रियते तदा उपमान अपि आगच्छति, उपमेय अपि आगच्छति। इन दोनों के बीच में भी समास होता है तो वह कर्मधारय बन जाता है। इति अनेक बार तुलना में एक संभावना की बात भी आ जाती है। यत्र वयम् इति अव्ययस्य प्रयोगं कुर्मः, वयम् उदाहरणानि पश्चात् द्रक्ष्यामः, तदापि कर्मधारयः समासः भवति। एवमेव एव बलं वयं यच्छामः। बहुत अधिक किसी वाक्य पर बल, किसी बिंदु पर बल देना चाहते हैं। इमं बिंदुं भवन्तः समासः इति पुस्तके सम्यक् रूपेण पठिष्यन्ति। पृष्ठ संख्या तत्र वर्तते, 7वें पृष्ठे भवन्तः तत्र द्रक्ष्यन्ति। कर्मधारयः नवधा और उसके रूप हैं। हम थोड़ी देर के बाद इसे भी जानेंगे, लेकिन यहाँ आप देखेंगे अवधारणा पूर्व पदः विद्या एव धनम, विद्या ही धन है, विद्या एव धनम, अत्र बलं दत्तम वर्तते, अतएव अवधारणा अस्ति। एवमेव आम्रः इति वृक्षः, दूरतः पश्यामि, दूर से देखा मैंने। किसी ने पूछा कौन सा वृक्ष है, मैंने कहा आम्र वृक्षः इति दृश्यते। इति संभावना लगाई, संभावना में इति का प्रयोग होता है। तदा अपि कर्मधारयः समासः भवति।
अनेन प्रकारेण कर्मधारयः समासः इति विशेषण विशेष्य मध्ये प्रकारत्रयं प्रमुखरूपेण तुलना संदर्भे यत्र उपमान उपमेय मध्ये भवति, संभावना संदर्भे पुनः अवधारणा संदर्भे। अत्र वयं वाक्यानि दृष्टवन्तः। एतेषु वाक्येषु यानि रेखाङ्कितानि पदानि सन्ति तानि वयम् एकवारं पुनः पश्यामः। विग्रहरूपं किं? रेखाङ्कितरूपाणि समस्तपदानि। अत्र पुरतः यत् लिखितमस्ति विग्रहरूपाणि। अतः पश्यन्तु, श्वेताम्बरं, श्वेतं च तत् अम्बरं विग्रहरूपं। नीलमेघः, नीलः मेघः विग्रहरूपं। घनश्यामः, घन एव श्यामः विग्रहरूपं। हिमशीतलं, हिमम् एव शीतलं विग्रहरूपं। जनकः राजऋषिः आसीत्, जनक राजऋषिः समस्तरूपं, परन्तु राजा ऋषिः एव विग्रहरूपम्। एवमेव करकिसलयेन समस्तपदं, परन्तु करः किसलयः एव विग्रहरूपम्। अग्रे अन्यानि वाक्यानि अपि सन्ति। वयं पुनः तानि वाक्यानि अपि पठिष्यामः। पुनः अन्ते एकवारं कानिचित् विशिष्टरूपाणि यानि सन्ति तत्रापि वयम् अवधानं दास्यामः। पुनः अग्रे यानि वाक्यानि सन्ति पश्यामः। अत्र अहं लिखितवान्, मम गृहस्य पुरतः नारिकेलवृक्षः अस्ति। अत्र नारिकेलवृक्षः समस्तपदम्। गंगा नदी उत्तरभारते प्रवहति। गंगा नदी इति समस्तपदम् उत्तरभारते अपि समस्तपदं वर्तते, परन्तु वयम् अत्र गंगा नदी सन्दर्भे चर्चां करिष्यामः। ऋषयः तपोधनस्य व्ययं न कर्तुम् इच्छन्ति। एकलव्यः द्रोणं गुरुदेवं मत्वा धनुर्विद्याभ्यासम् अकरोत्। अत्र वयं गुरुदेवं सन्दर्भे चर्चां करिष्यामः। यद्यपि धनुर्विद्याभ्यासम् अपि समस्तपदं वर्तते, परन्तु कर्मधारे दृष्ट्या वयं गुरुदेवम् इति अधिकृत्य चर्चां करिष्यामः। अस्मिन् प्रकोष्ठे छात्राणां 22 अस्ति। 22 इति पदम् अत्र समस्तपदं कर्मधारय रूपेण वर्तते। बेङ्गलूरु नगरे सर्वत्र मार्गस्य उभयपार्श्वयोः छायातरवः सन्ति। छायातरवः अत्र वयम् इति पदमधिकृत्य चर्चां करिष्यामः। यद्यपि बेङ्गलूरु नगरे पुनः उभयपार्श्वयोः अत्रापि समासः अस्ति एते समस्तपदे, परन्तु कर्मधारय दृष्ट्या वयं छायातरवः इति पदम् अधिकृत्य चर्चां करिष्यामः। अधुना भवन्तः स्वपुस्तकस्य 55 पृष्ठं पश्यन्तु। यानि अत्र रेखाङ्कितानि पदानि सन्ति तानि समस्तपदानि सन्ति। एतेषां पदानां विग्रहरूपं किम् अस्ति अस्मिन् पृष्ठे दत्तम्। पूर्वं ते विग्रहरूपं लिखितवन्तः, तत्पश्चात् समस्तपदं वर्तते। अहम् एकवारं पठामि। प्रारभ्यतः प्रथमवाक्यतः। यद्यपि अत्र तु सप्तमं वाक्यं पूर्वमस्ति, परन्तु प्रथमं वाक्यं वयं पूर्वं पठितवन्तः 1 तः 6 पर्यन्तम्। अहम् एकवारं तेषां पदानामपि समस्तपदानामपि विग्रहरूपं पठिष्यामि। श्वेतम् अम्बरं श्वेताम्बरं। नीलः मेघः नीलमेघः। घनः एव श्यामः घनश्यामः। हिमम् एव शीतलं हिमशीतलं। राजा ऋषिः एव राजऋषिः। करः किसलयः एव तेन करकिसलयेन। भवन्तः द्रक्ष्यन्ति अत्र तेन पदं प्रयुक्तमस्ति। किमर्थं? तत्र एकवारं वाक्यं पश्यन्तु।
करकिसलयेन वयं परिचय संदर्भे समास परिचय संदर्भे दृष्टवन्तः। पूर्वं समासः क्रियते, तत्पश्चात् वयं विभक्तेः योजनं कुर्मः। विभक्तिरूपमपि कथं भवति अथवा कारकरूपं कथं भवति, तत्र अन्तिमपदस्य यत् लिङ्गमस्ति, यत् वचनमस्ति, पूर्वं दृष्ट्वा एव नियमानुगुणं तदनुगुणम् एव वयं रूपं कुर्मः। नारिकेलः इति वृक्षः, नारिकेलवृक्षः। गङ्गा इति नदी, गङ्गा नदी। तपः एव धनं, तपोधनं। पुनः तस्य अत्रासीत् तपोधनस्य षष्ठी विभक्ति, अतः पश्चात् योजितवन्तः तस्य तपोधनस्य। पुनः अत्र पश्यन्तु गुरुदेवम्, अत्रापि समानरूपेण गुरुः एव देवः, गुरुदेवः तं गुरुदेवम्। 2+20 द्वाविंशतिः। छायाप्रधानः तरवः, छायातरवः। एतानि समस्तपदानि सन्ति। अत्र विग्रहरूपं वर्तते। वयं वाक्यानां द्वारा किञ्चित् अवगतवन्तः कर्मधारय इत्यनेन कः अभिप्रायः। वयं जानीमः अधुना किञ्चित् विशेषणविशेष्य मध्ये यदा समासः क्रियते तदा कर्मधारयः। अत एव अहम् उक्तवान् प्रायः रूपत्रयम् अस्माकं पुरतः तुलनादृष्ट्या, सम्भावनादृष्ट्या, अवधारणादृष्ट्या। अधुना एकः प्रश्नः अस्माकं पुरतः आगच्छेत्। कति रूपाणि सन्ति? रूपाणां सन्दर्भे वयम् अधुना प्रारम्भे यत् लिखितमस्ति तत् पश्यामः। तत्र 53 इति पृष्ठं पश्यन्तु। तत्र भवन्तः द्रक्ष्यन्ति यद्यपि अत्र तु 6 रूपाणि दत्तानि सन्ति, वयं पुनः अस्मिन् पुस्तके पुनः द्रक्ष्यामः 9 रूपाणि तत्र वर्तन्ते। वयं जानीमः विशेषणविशेष्य मध्ये भवति, तदधिकृत्य रूपमस्ति विशेषणपूर्वपदः। अर्थात् यदा विशेषणं पूर्वम् आगच्छेत्, विशेष्यं पश्चात् गच्छेत्, तदा विशेषणपूर्वपदः कर्मधारयः समासः इति। अत्र उदाहरणानि अपि सन्ति। जिस समय पूर्व पद विशेषण होता है, समास का उदाहरण दिया, फिर नीलोत्पलम, नीला कमल। अब यहाँ नीला, नीलम इति विशेषणम। अतः नीलम च तत् उत्पलम च विग्रह वाक्य। यहाँ पूर्व पद नीलम, उत्तर पद उत्पलम का विशेषण है, अतः विशेषण पूर्वम अस्ति। अत्रपि विशेषण पूर्व पद इति कर्मधारय समासः। यदा कदा उपमान पूर्व पदः, जिसमें पूर्व पद उपमान अर्थात जिससे तुलना की जा रही है, यथा हिम शीतलम, वयं पूर्वं दृष्टवन्तः उदाहरणेषु हिम शीतलम, हिमम एव शीतलम। किससे तुलना की गई? हिमम से, और हिमम पहले रखा गया है, हिम शीतलम इति। अतएव उपमान पूर्वपदः कर्मधारयः। यहाँ किसी शीतल वस्तु की तुलना हिम से की गई है, इसलिए हिम उपमान है और वह पूर्व पद के रूप में है, अतः समास बना उपमान पूर्व पदः। यदा कदा उपमान उत्तर पदः, अर्थात जहाँ उपमान बाद में होता है, उपमेय पहले आ जाता है। वयं पश्यामः स्पष्ट रूपेण लिखितम, जिसमें उत्तर पद पीछे आने वाला शब्द। अत्र कः अभिप्रायः? उत्तर इति पश्चात् इति। यत् पदं पश्चात् आगच्छति तस्मिन् संदर्भे उत्तर पदस्य प्रयोगः कृतः वर्तते। जिसमें उत्तर पद उपमान हो, जैसे नरसिंहः, समस्त पदम नरसिंहः एव, सिंह जैसा नर विग्रह रूपम आसीत्। यहाँ सिंह शब्द उपमान है जो उत्तर पद के रूप में है, और क्योंकि वह
पश्चात आया है तो इसलिए उपमानोत्तर पदः समास हो गया। हम ऊपर देखे थे उपमान पूर्व पदः, यहाँ है उपमान उत्तर पदः, स्थिति विपरीत हो चुकी है। फिर संभावना पूर्व पदः, हम यहाँ जान चुके हैं संभावना, और इस संदर्भ में इति का प्रयोग होता है। देखिए उदाहरण, जहाँ पूर्व पद संभावना को सूचित करता है, आम्र वृक्षः, आम्रः इति वृक्षः। अभी हमने अपने उदाहरणों में भी देखा था गंगा नदी। देखिए अष्टमम उदाहरणम, गंगा इति नदी, गंगा नदी। तो यहाँ संभावना के संदर्भ में है और यहाँ इति का प्रयोग इस संभावना की दृष्टि से आया है। अतः समासस्य नाम अस्ति प्रकारः अस्ति संभावना पूर्व पदः। फिर अवधारणा पूर्व पदः, अत्र वयं पश्यामः नैश्चित्यम् इति, जहाँ एक निश्चितता सी दिखाई देती है, किंचित बलस्य प्रयोगः तत्र क्रियते, यथा विद्या एव धनम, विद्या धनम, नैश्चित्यम तत्र वर्तते, निश्चितता है इसलिए लिखा। जहाँ पूर्व पद निश्चितता को सूचित करता है, जैसे विद्या धनम, विद्या एव धनम, तो यहाँ एव निश्चित के अर्थ में आया है, अतः विद्या ही धन है। इसमें यदि हम अवधारणा को देखते हैं, यानी जिसका अभिप्राय एव से पता लग रहा है, एव अव्यय पदम अत्र नैश्चित्यम प्रदर्शयति, अतएव पुनः अत्र अवधारणा पूर्व पदः समासः इति तत्र मन्यते, अत्र वयं दृष्टवन्तः। एवमेव मध्यम पदलोपी, जिसमें मध्य पद का लोप हो जाता है, यथा छाया तरहु, हम उदाहरण में देख चुके थे, छाया प्रधानः तरवः। अब यहाँ प्रधानः इति पद का लोप कर दिया गया है, यहाँ भी कर्मधारय है और यह कर्मधारय का रूप है मध्यम पद लोपी। अब हम इस पुस्तक को एक बार देखेंगे। अस्मिन् पुस्तके पृष्ठ संख्या 7 इति पश्यामः। तत्पुरुषः समानाधिकरणः कर्मधारयः, पाणिनि का सूत्र है, प्रथम अध्याय का द्वितीय पाद का 42वां, त्वाचत्वारिंशत् इति सूत्रम तत्र वर्तते। हम वहाँ सूत्र को नहीं देख रहे हैं, केवल उसका व्यावहारिक रूप देख रहे हैं। वयम अत्र केवलं व्यावहारिकं रूपं पश्यामः। अत्र प्रकाराः दत्ताः सन्ति, विग्रहः अपि दत्तः अस्ति, समासः अपि दत्तः अस्ति, पश्यामः। विशेषण पूर्वपदः नीलो मेघः, यहाँ जो नीलो दिखाई दे रहा है ये नीलः मेघः है, लेकिन संधि के कारण नीलो मेघः हो गया है, नील मेघः समस्त पदम। लेकिन यदा कदा विशेषणोत्तर पदः, विशेषणोत्तर अर्थात जहाँ विशेषण का उपयोग उत्तर होता है, पश्चात होता है, वैयाकरणः खसूचिः, वैयाकरण खसूचिः। विशेषणोभय पदः, यथा कदा ऐसी स्थिति भी आती है, शीतम उष्णम शीतोष्णम। आपके पाठ्यक्रम में यह नहीं दिया है, केवल संकेत के रूप में आप इसे देख सकते हैं। बहुत अधिक अवधान देने की आवश्यकता यहाँ इस समय नहीं है। विस्तरेण यदा भवन्तः पठिष्यन्ति वयं पुनः एक बार तत्र द्रक्ष्यामः। उपमान पूर्व पदः मेघ एव श्यामः, मेघ श्यामः। उपमानोत्तर पदः नरः व्याघ्रः एव नर व्याघ्रः। अवधारणा पूर्व पदः विद्या एव धनम, विद्या धनम। संभावना पूर्व पदः आम्रः इति वृक्षः, आम्र वृक्षः। मध्यम पदलोपः शाक प्रियः पार्थिवः, शाक पार्थिवः। यहाँ प्रिय का लोप हो चुका है, अतः मध्य में है यह। शाकस्य पार्थिवस्य च मध्ये अस्ति, अस्य लोपः अस्ति, अतएव अत्र मध्यम पद लोपे इति रूपेण वयं पश्यामः समासम्। मयूर व्यंसकादिः, ये एक गण के रूप में है। अन्यो देशः देशांतरम। मयूर व्यंसक, पाणिनि व्याकरण में अनेक इस प्रकार के सूत्र आएंगे जहाँ गण का अर्थात अनेक पदों का शब्दों का संग्रह किया गया है, तो मयूर व्यंसक उसी अर्थ में है। जब आप मूल रूप में विस्तार से पढ़ेंगे तो आप वहाँ समझिए, यहाँ केवलम संकेत रूपेण पश्यन्तु। पुनः अत्र
किञ्चित् व्याख्या अपि दत्ता वर्तते। भवन्तः यदि एकवारं पठिष्यन्ति, पठन्तु इति मम इच्छा अस्ति। किञ्चित् भवन्तः अधिकम् अवगमिष्यन्ति इति अपि अपेक्षा अस्ति। पुनः वयं स्वपुस्तकं कोविदं पश्यामः। तत्र 55 पृष्ठं तत्र लिखितमस्ति विशेषः। केचन विशिष्टनियमाः अपि सन्ति। विशिष्टः बिन्दुः अपि किञ्चित् अत्र उक्तः, पश्यामः। विशेषण पूर्ण पद कर्मधारय का विग्रह दो प्रकार से किया जा सकता है। वयं ज्ञातवन्तः विशेषण पूर्ण पद कर्मधारय। अस्मिन् संदर्भे वयं तत् पूर्वं दृष्टवन्तः। नीलोत्पलम् अहम् उक्तवान्, च तत् अहं कोष्टके स्थापितवान्। नीलम् उत्पलम् और नीलं च तत् उत्पलम् प्रकारद्वयमस्ति लेखनस्य विग्रहस्य। तस्मिन् संदर्भे किञ्चित् स्पष्टता वर्तते। द्वितीय प्रकार के विग्रह के संदर्भ में समस्त पद में विद्यमान विशेष्य तथा विशेषण के लिंग तथा वचन की ओर विशेष रूप से ध्यान देना चाहिए। यतः मध्य वयं प्रयोगं कुर्मः च तत्। ये सदैव च तत् का प्रयोग नहीं होगा। तत् सदैव नहीं रहेगा। च तो अव्ययी पद है, चल जाएगा, लेकिन तत् सदैव नहीं होगा। निर्भर करता है जिनमें समास हो रहा है। येषां मध्ये समासः अस्ति तेषां पदानां शब्दानां वा लिंगम किम वचनम किम इत्यस्मिन् संदर्भे तत्र उक्तमस्ति। तत्र अवधानस्य आवश्यकता। उदाहरणं यच्छन्ति। उन्नत बालकः, उन्नतश्चासौ बालकश्च लंबा बालक। उन्नत अर्थात ऊंचाई वाला। अत्र पश्यन्तु, उन्नतश्चासौ। यहाँ संधि कर दी गई है। विसर्ग के पश्चात च है, इसलिए श बन गया है। च का अ और असौ का अ मिलकर आ बन गया है। अतः भ्रमित मत होइएगा। भ्रमितः मा भवन्तु। तत् संधि संदर्भे तो लिखितमस्ति उन्नतश्चासौ बालकश्च एवं बालकश्च बालकः च। अधुना अत्र बालकः अस्ति, पुल्लिंगे अस्ति, एक वचने अस्ति, अतएव असौ इति पदस्य प्रयोगः कृतः वर्तते। यदि बालक स्थाने बालिका भवेत् तदा पश्यन्तु किं भवति। अग्रे वयं पश्यामः। उन्नत बालिका, उन्नता चासौ बालिका च लंबी बालिका उन्नता। अत्र ता भविष्यति। अत्र बालकः आसीत्, अतएव उन्नतः। अत्र बालिका यदि भविष्यति उन्नता। एवमेव उन्नत भवनं लिंग दृष्ट्या पश्यन्तु। उन्नतं च तत् भवनं नपुंसकलिंगे। अतएव उन्नतं च तत् भवनं ऊंचा भवन। भवनं नपुंसकलिंगे अस्ति, अतएव उन्नतमपि नपुंसकलिंगे अस्ति। अतएव तत् अपि नपुंसकलिंगे तत्र वर्तते। यदि बहुवचने भवेत् उन्नताश्च ते बालकः च, बालकः अस्ति, अतएव उन्नताः। परिणामतः ते बहुवचने। अतएव ते वदन्ति यदा वयम् अनेन प्रकारेण द्वितीय प्रकारेण अर्थात नीलं च तत् उत्पलं च अनया शैल्या यदा वयं लिखामः तदा विशेषण विशेष्य संदर्भे किंचित विशिष्टम अवधानं भवेत्। उन्नत बालिकाः उन्नताश्च ताः बालिकाश्च। बालिकाः स्त्रीलिंगे अस्ति, बहुवचने अस्ति, अतएव उन्नताः इति पदस्य प्रयोगः। पुनः संधि कारणात् श इति अभवत्। एवमेव ताः। अतएव वयं पश्यामः अग्रिमम् उदाहरणम्। उन्नत भवनानि उन्नतानि च तानि भवनानि च ऊंचे भवन। अर्थात भवनानि नपुंसकलिंगे, अतएव उन्नतानि एवमेव तानि। अत्र वयं पश्यामः यदा कर्मधारयः समासः भवति, विग्रह यदि क्रियते, किंचित अवधानम् अस्माभिः तत्र दातव्यं, यथा अत्र वयं दृष्टवन्तः। अनेन प्रकारेण वयं कर्मधारय समास संदर्भे पठितवन्तः। अहं संक्षेपेण वदामि। विशेषण विशेष्य मध्ये यः समासः सः समासः कर्मधारयः इति। प्रायः वयं त्रिषु संदर्भेषु कर्मधारय समासम् इति
कुर्मः तुलनादृष्ट्या, संभावनादृष्ट्या, अवधारणादृष्ट्या। प्रायः तत्र 9 भेदाः सन्ति, अस्माकं पुस्तके 7 भेदाः सन्ति इति। वयं वाक्येषु प्रयोगमपि दृष्टवन्तः। अग्रे अपि भिन्नेषु पाठेषु अनेकानि तादृशानि उदाहरणानि भविष्यन्ति यत्र कर्मधारयः समासः अस्ति। यद्यपि तत्र कोऽपि अन्यः समासः पाठ्यते, परन्तु कर्मधारयः अपि आगच्छति। कृपया तत्र पश्यन्तु कस्मिन् पदे कर्मधारयः इति समासः वर्तते। अन्ते अस्माकं पुस्तकं यत् समासः अस्ति अत्रापि कर्मधारयः सन्दर्भे किञ्चित् विशिष्टम् उक्तमस्ति। वयं तदपि पठिष्यामः इति मम आशा। अहं चिन्तयामि अनेन प्रकारेण पुनः पुनः अभ्यासस्य आवश्यकता। अस्मिन् पुस्तके एव यः अभ्यासः प्रदत्तः वर्तते वयं तत् करिष्यामः। पुनः पाठस्य अन्ते उत्तराणि अपि सन्ति। वयम् उत्तरैः सह स्व उत्तरस्य मेलनमपि करिष्यामः। यदि किञ्चित् मेलनं न भवति चिन्तनीयं। भवन्तः प्रष्टुमपि ये समीपे वसन्ति जानन्ति पृच्छन्तु, अथवा अस्माभिः सह सम्पर्कं साधयतु इति उक्त्वा विरमामि। धन्यवादः।